वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं। जय द्वारकाधीश, जय मुरलीधर। मारू नाम कोठिया निखिल રાજેશભાઈ છે। હું ધોરણ 8માં અભ્યાસ કરું છું। આજે હું 12મા અધ્યાયના 1 થી 5 શ્લોકોનું પૂજન કરીશ। દ્વાદશ અધ્યાય। અર્જુન ઉવાચ એવં સતતયુક્તા ये भक्तास्त्वां पर्युपासते ये चाप्यक्षर अव्यक्तं तेषां के योगवित्तमः। श्री भगवान उवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेता ते मे युक्ततमा मताः। ये त्वक्षरमनिन्वेष्य अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्वं च कूटस्थमचलं ध्रुवं सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धय ये प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोदिक्तरस्तेषा अव्यक्ताश्चेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। जय द्वारकाधीश, जय श्री कृष्ण।